रुद्रानागस्वदितिर्वना नागं सोमः पवित्रमत्येतिरेभन् सचित्रचित्रं चिदन्तमस्मै चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिं परवीरं बृहन्तं चन्द्रचन्द्राभिर्गुणते युवस्व ॐ अपैतु मृत्युरमृतन्न आगन्वैवस्वतो न अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्येयतागं रयिः सजतान्नश्यजेपतिः परं मृत्यो अनुपरे हि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागं रीरिषामातवीरान् वातं प्राणं मनसान्वारभामहे प्रजापतयो भवनस्य गोपाः स न मृत्यास्रायतां पात्वगं हसजग्जेवाजरामशेमहे अमुत्रभूयाददयद्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्योहता मृत्युमस्मिन् हरिगं हरन्तमनुयन्ति देवा विश्वस्येषानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमागादयनं मा विवधीर्विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्वातिमृत्युं तराम्यहम् माच्छिद मृत्यो मावधीर्मा मे बलं विवृहो मा प्रमोषेः प्रजां मा मे रीरिष आयुरुग्ररुचक्षसन्त्वा हविषा विधेम मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वदेः पितरं मोदमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयज्ञस्यावपतयोरयीनाम् एकमिषे विष्णुस्त्वान्वेतो